समासशक्तिनिर्णयः वैयाकरणभूषणसारः समासशक्तिनिर्णयः व्यपेक्षावादस्यैव युक्तिभाष्यविरुद्धत्वात् तन्मूलकः पूर्वपदार्थप्रधानः इत्याद्युत्सर्गोऽपि अयुक्तः किन्तु रेखागवयन्यायेन उत्सर्गोऽपि परम्परया एव बोधकः इत्याशयेन समाधत्ते। व्यपेक्षावादस्यैव युक्ति इदानीं व्यपेक्षावादः समासविषये व्यपेक्षावादः अन्यः वादः कः एकार्थीभाववादः व्यपेक्षा रूप सामर्थ्यम एकार्थीभावरूप सामर्थ्यम व्यपेक्षावादः इत्युक्ते परस्परं व्यपेक्षा अस्ति इति यः वादः सः व्यपेक्षावादः एकार्थीभावः एव अस्ति इति यः वादः सः एकार्थीभाववादः अथवा व्यपेक्षावादः एकार्थीभाववादः तदेव किल। समासे अन्ततो गत्वा अन्तर्भूतत्वेन द्वे पदे स्तः राजपुरुषः तदेव प्रसिद्धम् उदाहरणं। समासस्य फलं तावत् ऐकपद्यं राजपुरुषः इति एकमेव पदं यद्यपि एकमेव पदं तथापि अवान्तरपदयोः गणनम् अस्ति वा न वा अवान्तरपदयोः स्वीकारः अस्ति वा न वा इति प्रश्नः। अवान्तरपदयोः व्यवहारः प्रक्रियादशायां विद्यते। अत्रैव पश्यतु राजन् इत्यत्र राजन् इत्यस्य पदत्वे सति एव पदत्वे अङ्गीकृते एव राजन् इत्येतत् एकं पदम् इति अङ्गीकारे कृते एव राजन् इति पदं तच्च प्रातिपदिकसंज्ञकं पदम् इति कृत्वा किं सूत्रं तत् नलोपः प्रातिपदिकस्य इति सूत्रेण नकारस्य लोपः भवेत्। यदि समास अन्तर्भूतयोः सर्वथा पदत्वमेव परन्तु प्रक्रिया इत्युक्ते परिनिष्ठितदशायाः प्राक् काचन दशा इति भेदः विद्यते। यतः राजन् इत्यत्र नकारस्य लोपः कर्तव्यः तदनन्तरं राजपुरुष इति कर्तव्यं तदनन्तरं प्रातिपदिकसंज्ञा तदनन्तरमेव सुबुत्पत्तिः। एवञ्च किञ्चित् किं पौर्वापर्य भेदः विद्यते। तथापि सर्वथा समासस्य अन्तर्भूतत्वेन किञ्चित् पदं नास्ति इति न अस्ति इति अङ्गीकारः किञ्चित् पूर्वं कस्यांचित् पूर्वावस्थायां विद्यते एव सः व्यवहारः। एवञ्च अस्माकमपि समासे पूर्वं पदम् एकं अपरं पदं पूर्वं पदम् इत्येवम् अस्माकं व्यवहारः अस्ति। तस्मिन् पक्षे पूर्वपदस्य उत्तरपद अपेक्षा इति वदामः परन्तु तत् शब्दस्य शब्दापेक्षा कदापि न भवति। शब्दार्थस्य एव इतरशब्दार्थविषयक अपेक्षा भवति। एवञ्च पूर्वपदार्थस्य उत्तरपदार्थापेक्षा विद्यते उत्तरपदार्थस्य पूर्वपदार्थापेक्षा विद्यते। कथं पुरुषः नाम सेवकः इत्युक्ते कस्य सेवकः इति पुरुषपदार्थः राजपदार्थम् अपेक्षते। राज्ञः इत्युक्ते राजसम्बन्धविशिष्टः कः इति सम्बन्धिपदार्थस्य अपेक्षा विद्यते। अस्यापि राज्ञः इति षष्ट्यन्तस्य राज्ञः इत्युक्ते राजसम्बन्धः इत्येव किल अर्थः। तर्हि राजसम्बन्धः इत्युक्ते राजसम्बन्धविशिष्टः कश्चन कः। एवञ्च परस्परव्यपेक्षा विद्यते।
एवञ्च परस्परव्यपेक्षा विद्यते समासे अपि। कथनस्य इदं तात्पर्यं समासात् अनन्तरम् ऐकपद्ये एकपदत्वे जाते अपि एकपदत्वे निष्पन्ने अपि एकपदत्वाङ्गीकारे कृतेपि अवान्तरभूतपदार्थयोः परस्परम् अपेक्षा विद्यते, विशिष्टापेक्षा विद्यते, व्यपेक्षा इति कश्चन। तथा न ऐकपद्यम् अङ्गीकृतं किल। एवञ्च राजपुरुषः इत्यत्र राज इति एकं पदम् अस्ति इति पृथक् नाङ्गीकर्तव्यं। पदमस्ति इति अङ्गीकारः, पदस्य अर्थः अस्ति इति अङ्गीकारः, अयं पदार्थः इतरपदार्थम् अपेक्षते इति तत्सर्वं मास्तु। राजपुरुष इति समूहात् राजसम्बन्धी पुरुषः इति कस्यचित् अर्थविशेषस्य प्रतीतिः भवति। तत्र राज इति पर्यन्तम् अर्थः राज इति शब्दात् आगतः। सम्बन्धी इत्यत्र सम्बन्धशब्दः तत्र लुप्तषष्ठ्याः भवति। एवञ्च सम्बन्धी सम्बन्धविशिष्टः इति तत्र विशिष्टपदार्थस्य प्राप्तिः अन्येन केनापि प्रकारेण संसर्गमर्यादया भासते इत्येवं वक्तव्यं वा। पुरुषपदार्थस्य प्राप्तिः पुरुष इति शब्दभागात् अंशात् भवति। एतत् सर्वं मास्तु। सम्पूर्णात् समस्तपदात् राजसम्बन्धी पुरुषः इत्यर्थः भवति इति एकः पक्षः। व्यपेक्षावादः विद्यते किल, सः वादः युक्तिविरोधः अपि अस्ति, भाष्यविरोधोऽपि अस्ति इति कारणात् तं पक्षं त्यक्त्वा एकार्थीभावरूप पक्षम् अङ्गीकरोति। व्यपेक्षावादस्यैव एवकारः तत्रैव अस्ति वा? व्यपेक्षावादस्य एवम् एतादृशरीत्या युक्तिभाष्यविरुद्ध अथवा एव इति यदि पक्षः तदानीं भिन्नक्रमेण अन्वयः इति कश्चन उपायः। व्यपेक्षावादस्य युक्तिभाष्यविरुद्धत्वादेव तत्र अन्वयः भवति। तन्मूलकः पूर्वपदार्थप्रधानः उत्तरपदार्थप्रधानः इति एते वादाः सन्ति किल। पूर्वपदार्थस्य प्राधान्यं पूर्वपदार्थप्रधानः अव्ययीभावः। अव्ययीभावः पूर्वपदार्थप्रधानः इति कदा अङ्गीकर्तुं शक्यते? पूर्वम् एकं पदम् अस्ति इति अङ्गीकारे, पूर्वपदस्य अर्थः अस्ति इति अङ्गीकारे एव पूर्वपदार्थप्रधानः इति वादः भवति। पूर्वम् इति एकं पदम् अस्ति इति अङ्गीकर्तुं न शक्यते भाष्यविरोधात् युक्तिविरोधात् इत्युक्ते तन्मूलकः अयं वादः। कः वादः? पूर्वपदार्थप्रधानः इति अयमपि वादः निरस्तः भवति। यत् एवकारस्य तत्र अन्वये सौकर्यं भवति। व्यपेक्षावादस्य युक्तिभाष्यविरुद्धत्वादेव, यतः व्यपेक्षावादः युक्तिभाष्यविरुद्धः अत एव तन्मूलकः। मूलं यदि नष्टं तर्हि मूलमाश्रित्य यः वादः सोऽपि नष्टः एव किल। मूले कुठारच्छेदः इति वदन्ति किल। अतः तन्मूलकः पूर्वपदार्थप्रधानः इत्यादि उत्सर्गोऽपि अयुक्तः। उत्सर्गः इत्युक्ते को नाम तत्पुरुषः, तत्पुरुषसमासः, को नाम बहुव्रीहिः इत्युक्ते उत्सर्गतः एकं लक्षणं वक्तव्यं। तदनन्तरं तावत् विशेष अपवादलक्षणं वक्तुं शक्यते। एवमेव सर्वत्र लोकव्यवहारः। एकं लक्षणम् इत्युक्ते एकः नियमः इति सामान्यतया वदामि अहं। सर्वेषां यथा अन्वयः तथा प्रथमं वयं वदामः, तदनन्तरं परिष्कुर्मः। तस्य न, तस्य एतत् न, तस्य किमपि न मास्तु इति निषेधः। तस्य तावत् तत्र प्राप्तस्य स्थाने अन्यः कश्चन इति अपवादः, प्रसज्यप्रतिषेधः, अपवादः एवं वदामः। एवञ्च सः वादः पूर्वपदार्थप्रधान इत्यादि वादः उत्सर्गः एव। इत्यादि उत्सर्गः सोऽपि अयुक्तः। उत्सर्गोऽपि युक्तः स्यात् किल। एवञ्च कश्चन वदति पूर्वपदार्थप्रधानः उत्तरपदार्थप्रधानः इति तावत् उत्सर्गः। उत्सर्गतः इत्युक्ते प्रायः अयं भवति, कुत्रचित् न भवति। कुत्रचित् इत्युक्ते पूर्वपदार्थप्रधानः अव्ययीभावः इत्युक्ते कुत्रचित् कुत्र उन्मत्तगङ्गं
तदपि किल तत्र किं भवति अन्यपदार्थस्य प्राधान्यं भवति परन्तु अव्ययीभावः एवञ्च तादृशस्थलेषु अपवादः पूर्वोदात्तप्रधानः इति लक्षणं तावत् उत्सर्गलक्षणम् अपवादः तावत् अन्यः कश्चन इत्युक्ते एतदेतत् सूत्रनिष्पन्नसमासाः तावत् यद्यपि उत्तरपदार्थप्रधानाः तथापि एते अव्ययीभावाः एव इति अपवादः इति कश्चन चिन्तयति तदपि असङ्गतमिति वदति एवञ्च उत्सर्गोपि अयुक्तः किन्तु रेखागवयन्यायेन उत्सर्गोपि परम्परया बोधकः रेखागवयः गवयः गो नाम गवयः इति पृष्टे गोसदृशः गवयः इति वदति अयं कश्चन उपायः प्रकारः इत्युक्ते शिष्यः गामेव जानाति गोसादृश्यं किम् इति सः जानाति गोसादृश्यविशिष्टः अन्यः कश्चन यः एतादृशसादृश्य गोसादृश्यविशिष्टः कश्चन सः गवयः इति मनसि सः निश्चिनोति एवञ्च भवतु अयं तावत् किम् उपमानप्रमाणम् इति उच्यते अन्यः यः गवयं न जानाति सः कृष्णफलके सुधाखण्डेन विलिख्य रेखया रेखा लैन् आर्ट् इति वदति किल रेखया चित्रणं कृत्वा अयमेव गवयः इति वदति यदि अयं गवयः तर्हि गवयं दृष्ट्वा अयं गवयः मम भीतिं जनयतु इति शिष्यः पृच्छति भीतिं जनयद्वा नैव जनयति अस्मात् गवयात् मह्यं क्षीरं प्रयच्छ इति गोसादृश्यं विद्यते किल इत्युक्ते अध्यापकः क्षीरं दातुं दोग्धुं शक्नोति वा एवञ्च रेखागवयः इत्युक्ते रेखया यत् चित्रं कृतं तेन चित्रेण तस्मिन् चित्रे गवयः इति यः व्यवहारः विद्यते सः किमित्युच्यते रेखागवयः सः गवयः रेखागवयः किं करोति इत्युक्ते यद्यपि अयं गवयः नास्ति तथापि गवयः इति रेखां दृष्ट्वा यः व्यवहारः सः व्यवहारः तस्य व्यवहारस्य कियत्पर्यन्तं किम् उन्नयनं कुत्र तस्य व्यवहारस्य समाप्तिः इति कृते वास्तविकगवयबोधपर्यन्तम् अस्य व्यवहारस्य सत्वं वास्तविकगवये दृष्टे तावत् रेखां गवयं त्यजति एवं च वास्तविक अव्ययीभावादिलक्षणग्रहणपर्यन्तम् अयम् उत्सर्गः रेखागवयवत् तिष्ठति किन्तु एवञ्च उत्सर्गलक्षणम् इति मास्तु उत्सर्गलक्षणम् इत्युक्ते किं भवति क्वचित् केषुचित् लक्ष्येषु सः उत्सर्गः अन्वेति केषुचित् नान्वेति एवमेव किल इदानीं तावत् कुत्रापि नान्वेति इत्यर्थः अयं गवयः एव कृष्णफलके यः अस्ति सः गवयः एव केवलं रामं प्रति सः गवयः किं करोति दुग्धं प्रयच्छति कृष्णं प्रति तावत् न दुग्धं प्रयच्छति इति न कमपि प्रति किमपि न ददाति किल अतः उत्सर्ग अपवादयोः विषये उत्सर्गलक्षणस्य कुत्रचित् कुत्रचित् न वक्तव्यं बहुत्र तस्य व्याप्तिः भवति तस्य उत्सर्गलक्षणमेव कुत्र अन्वेति तदेव लक्षणं व्याप्तं किल भवति व्यापकं भवति उत्सर्गः व्यापकः अपवादः तावत् व्याप्यः विद्यते न्यूनदेशवृत्तित्वमेव अपवादस्य भवति तदपि न इति वदति किन्तु रेखागवयन्यायेन उत्सर्गोऽपि परम्परया एव बोधकः इति आशयेन समाधत्ते किमपि समाधत्ते किं समाधत्ते समासे खलु भिन्न इव शक्तिः पङ्कजशब्दवत् इति एकः विषयः पङ्कजशब्दवत् समासे भिन्ना एव शक्तिः खलु पङ्कजम् इति शब्दे सर्वैः अपि यथा वा भिन्ना शक्तिः अङ्गीकार्या इति वदति परन्तु ते किं वदन्ति अस्माभिः नाङ्गीक्रियते अस्माभिः लक्षणा एव अङ्गीक्रियते इति ते वदेयुः நான் தான் ஒரு இடத்துல சொன்னேன் ஒரு இடத்துல ராஜஸ்தான் मध्ये काचन अत्रैव धात्वर्थप्रकरणे
एकः वादः राजस्थान मध्ये कस्मिंश्चित् विश्वविद्यालये अस्माभिः सर्वैः भाषणसमये तत्र न सदसि न प्रकोष्ठे आवासप्रकोष्ठे भाषणसमये शब्दः किम् आगत्य वदति वा न अहं पङ्कजशब्दः अहं लक्षणया एव पद्मरूपम् अर्थं बोधयामि इति शब्दः वदति वा शब्दः ननु मम तत्र शक्त्या एव अहं पद्मरूपम् अर्थं बोधयामि वदति वा वदति अस्माभिरेव किं चेत् कस्य अङ्गीकारे दोषः न भवति इति शास्त्रकारैः एव क्रियते किल वस्तुतः शब्दे लक्षणः अस्ति वा योगी कश्चन विद्यते सम्यक् योगाभ्यासं कृत्वा आं पङ्कजशब्दे किमस्ति लक्षणः एव अस्ति सा वक्तुं शक्नोति वा नैव एवञ्च लक्षणाङ्गीकारे के दोषाः शक्त्यङ्गीकारे के दोषाः कुत्र वा लाघवं तदेव चर्चा अन्यत् किमपि नास्ति इति अस्माभिः भाषणसमये उक्तं बहूनां वृत्ति अयम् एकः विषयः इदानीं तदाधारीकृत्य अधस्तात् पश्यामः तत्र व्यपेक्षावादस्यैव अधःस्वार्थवृत्तिरूपत्वेन वर्णितस्य एव व्यपेक्षावादः विद्यते किल व्यपेक्षासामर्थ्यं विद्यते किल तत्र अधःस्वार्था वृत्तिः अङ्गीक्रियते वृत्तिः नाम का इत्युक्ते शब्दनिष्ठः कश्चन व्यापारविशेषः शब्दनिष्ठव्यापारः एव किमिति उच्यते वृत्तिः शब्दे कः व्यापारः अस्ति इत्युक्ते अर्थबोधकत्वम् इति कश्चन धर्मः विद्यते स एव किमित्युच्यते व्यापारः विद्यते वा एवञ्च शब्दे अर्थबोधकत्वरूपव्यापारः यः अस्ति सः किमित्युच्यते वृत्तिः इत्युच्यते वृत्तिः किं करोति कुत्रचित् वृत्तिः स्वार्थं जहाति कुत्रचित् वृत्तिः स्वार्थं न जहाति एवञ्च यत्र वृत्तिः स्वार्थं जहाति सा वृत्तिः जहत्स्वार्था वृत्तिः अवगतं वा स्वस्य अर्थः पश्यतु इदानीं कुत्र पश्यामः जहत्स्वार्था वृत्तिः इत्युक्ते राजपुरुषः इत्येव स्वीकुर्मः तदेव प्रकृतं विद्यते किल तत्र राजपुरुषः इति विद्यते किल तत्र राजसम्बन्धी पुरुषः इति अस्ति अथवा पङ्कजम् इति शब्दं स्वीकरोतु पङ्कजम् इत्यत्र पङ्कजनिकर्ता यदि नपुंसकलिङ्गं तर्हि पङ्कजनिकर्तृ कर्तृकर्तृणी कर्तृणी एव किल पङ्कजनिकर्तृ इति अस्ति तत्र पङ्क इति भागात् पङ्करूपार्थस्य प्राप्तिः ज इत्यस्मात् तावत् जनि इति अर्थस्य प्राप्तिः तत्र ड पङ्कजम् इति जनेर् डः इति सूत्रम् एवञ्च तस्मात् प्रत्ययात् कर्तृरूपस्य अर्थस्य प्राप्तिः परन्तु पङ्काधिकरणकजनिकर्ता पङ्कम् अधिकरणत्वेन आश्रित्य यः जननव्यापारः अस्ति तस्मिन् जननव्यापारे यः कर्ता अस्ति स एव किमित्युच्यते पङ्कजनिकर्ता कर्तृ पङ्कजम् परन्तु पङ्कम् आधारत्वेन आश्रित्य यत् जननं तस्मिन् जनने बहवः कर्ताः सम्भवन्ति कीटाः अपि कृमयः अपि तद्वत् व्रणमपि भवति अस्माकम् एतत् सर्वं तावत् पङ्क अधिकरणकजनि कर्तृरूपाणि एव व्रणं त्यजतु अन्यत् सर्वं न एवञ्च एतत् सर्वं पङ्कजमिति निर्दिश्यते वा न तर्हि पद्ममेव निर्दिश्यते तर्हि पङ्कज इति शब्दे यः व्यापारः या वृत्तिः विद्यते सा वृत्तिः किं करोति इत्युक्ते स्वार्थं नाम तस्मिन् समुदाये अवान्तरपदे ये स्तः तयोः पदयोः पृथक् पृथक् यौ अर्थौ स्तः तौ अर्थौ
न जहाति परन्तु नूतनम् अर्थं प्रयच्छति। तेन साकम् अधहत् स्वार्था वृत्तिः इत्युक्ते तयोः पदयोः यः अर्थः तम् अर्थं तावत् न त्यजति परन्तु तेन साकं नूतनम् अर्थं प्रयच्छति। सा तादृशवृत्तेः किं नाम अजहत् स्वार्था वृत्तिः। एवञ्च एवं वक्तव्यं तत्र जहाति पदानि जहाति जहति इति वक्तव्यं किल। एवञ्च जहति पदानि स्वार्थान् बहुवचनं वदामि अहं। जहति पदानि स्वार्थान् यया सा यया वृत्त्या। पङ्कजम् इत्यत्र यस्याः वृत्तेः अङ्गीकारेण या वृत्तिः किं यया वृत्त्या पदानि तत्र विद्यमानपदे के पङ्कज इति पदानि स्वार्थौ किं स्वकीय अर्थान् जहाति अथवा जहति जहीतः वा जहीतः पदे इति पक्षे पदे स्वार्थौ जहीतः यया जहीतः सा जहत् स्वार्था वृत्तिः। நீ விடுறதுக்கு நான் தான்டா காரணம். பதங்கள் தன்னுடைய அர்த்தத்தை விடுறதுக்கு யார் காரணம்? விருத்தி காரணம். அதனால் விருத்திக்கு ஜஹத் ஸ்வார்த்தா விருத்தி புரிஞ்சுதா? அப்போ அந்த இடத்துல ஸ்வசப்தத்தை எப்படி வாங்கிக்கணும்னா அப்போ பதானின்னு ஒன்றுக்கு நாம் அங்கீகாரம் பண்ணிடணும் இல்லையா? ஜஹதி ஸ்வார்த்தானு யயா यया स्वार्थान् जहति के जहति पदानि इत्यन्ति। एवञ्च तस्याः वृत्तेः जहत् स्वार्था वृत्तिः। अतः यत्र तावत् न जहाति अथवा न जहति सा वृत्तिः अजहत् स्वार्था। अजहत् स्वार्था एवञ्च अजहत् स्वार्था वृत्तिं यदि अङ्गीकुर्मः तदानीमेव व्यपेक्षा सामर्थ्यस्य प्राप्तिः। यदि वृत्तिः किं वदति अवान्तरपदयोः अर्थं वृत्तिः त्यजति अथवा वृत्तिः त्याजयति वृत्तिः त्याजयति पदे त्याजयति पदत्ते विडुम्बडि पण्றது तदानीं किं भवति अपेक्षा एव न भवति किल। परस्परं प्रेम कदा भवति यदा द्वौ स्तः अन्ततो गत्वा। यदा एक एव अस्ति तदानीं प्रेम न भवति किल। तद्वत् यदा अस्माभिः अजहत् स्वार्था वृत्तिः अङ्गीक्रियते तदानीमेव व्यपेक्षावादः व्यपेक्षासामर्थ्यस्य प्राप्तिः। अजहत् स्वार्था वृत्तिरूपत्वेन वर्णितस्य व्यपेक्षावादस्य व्यपेक्षावादः मास्तु व्यपेक्षासामर्थ्यस्य युक्ति इति वृषभ यावक शब्दघटकयोः वृष याव शब्दयोः अनर्थकत्ववत् वृत्तिघटकयोः राजपुरुषपदयोः अनर्थकत्वकल्पनम् इत्युक्तयुक्ति गौरवरूप वक्ष्यमान युक्ति इत्यर्थः। अवगतः वा? अयं अस्ति वा? मूल आगतः। यावकः इति वदामः यदि तावत् अजहत् स्वार्था वृत्तिः इदानीं व्यपेक्षावादः युक्तिविरोधः इत्युक्ते व्यपेक्षावादस्य मूलभूता या वृत्तिः अजहत् स्वार्था वृत्तिः सा अपि युक्तिविरुद्धा इति वक्तव्यं। तत् कथम् इत्युक्ते यावकः इति विद्यते अन्यः शब्दः कः? वृषभः इति विद्यते। तत्रापि यदि अजहत् स्वार्था वृत्तिम् अङ्गीकुर्मः तर्हि तत्रापि अवयवानाम् अर्थः स्यात्। अवयवानां यदि अर्थः अङ्गीकर्तव्यः अङ्गीक्रियते तर्हि वृषशब्दस्यापि अर्थः यदि वृषशब्दस्यापि पृथक् अर्थः यदि स्वीक्रियते अर्थं स्वीकुर्मः तर्हि भा इति किमर्थम् इति स्यात्। यावकः इत्यत्रापि एवं स्यात्। अतः
वृषभ यावक शब्द घटकयोः वृष याव शब्दयोः अनर्थकत्ववत् तत्र किं वदामः तत्र एवञ्च वृषभशब्दे विद्यमान ऋषभशब्दः अनर्थकः अङ्गीकारे एव वकारस्य सार्थक्यं स्यात् तद्वत् यावक इत्यत्रापि किं याव इत्यस्य अनर्थकत्वे एव क इत्यस्य सार्थक्यं स्यात् अन्यथा का इति व्यर्थः यावक इत्यत्र याव इत्यस्य एव अर्थः का इति சும்மா நம்ம மாதிரி காலேஜில் இருக்கார் அப்படி ஆகிடும் கடைசியில் அது கூடாதுங்க யாவக ऋषभ यावक शब्द घटकयोः वृष याव शब्दयोः अनर्थकत्ववत् वृत्ति घटकयोः वृत्ति अवयवीभूतयोः कयोः राज इति पदस्य पुरुष इति पदस्य च पुरुषपदयोः अनर्थकत्वकल्पनम् एवञ्च इति उक्तयुक्तिविरोध गौरवरूपवक्ष्यमाणयुक्ति तर्हि तथा अङ्गीकारे किं भवति गौरवं नाम किं तर्हि वृष वृषभः इति किमर्थं यव इत्येव वदतु यावक इति किमर्थम् इति प्रश्नः एवञ्च गौरवं स्यात् कदा एकदेशस्य अर्थ अङ्गीकारे न वृषभ इत्यत्र तावत् वृष इति अनर्थकः इति अङ्गीकारे गौरवं न भवति भाष्य नानाकारकात् अस्मदोः आदेशप्रतिषेधः इत्यादि भाष्य इत्यर्थः सः अन्यः विषयः तं त्यजामि अहं विरुद्धत्वादिति निरुक्तयुक्तिभाष्यविरोधात् निरुक्त इत्युक्ते एवम् उक्त इत्यर्थः निरुक्त युक्तिभाष्यविरोधात् तन्मूलकः व्यपेक्षावादमूलकः कः व्यपेक्षावाद पूर्वपदार्थप्रधानः इत्यादि இப்போ நீங்கள் எல்லாத்தையும் ஞாபகம் வச்சுக்கணும் இப்போ इत्युक्ते अजात्स्वार्थावृत्तिः तस्मिन् पक्षे व्यपेक्षासामर्थ्यं व्यपेक्षावादः व्यपेक्षासामर्थ्यमित्येव भवति व्यपेक्षावादः तत्रैव पूर्वपदार्थप्रधानः इत्यादि இது மூணும் ஞாபகம் வச்சுக்கணும் அப்படி ஒரு மாதிரி நொட்டு பண்ணால் தான் கிடைக்கணும்னு ஓடுவோம் சரியா அப்புறமா व्यपेक्षावादे पूर्वोत्तरपदयोः अर्थवत्व सत्वात् इति भावः विपेक्षा पूर्वोत्तरपदयोः अर्थवत्व सत्वादेव विपेक्षावादः भवति अयुक्तः इति विपेक्षावादस्य युक्तिभाष्यविरुद्धत्वेन अयुक्तत्वे सति विपेक्षावादः युक्तिविरुद्धः भाष्यविरुद्धः इति यदि तदुपजीव्यस्य तदुपजीव्यः तन्मूलकः मूलं तावत् किं भवति उपजीव्यं भवति तदाधारीकृत्य यः भवति सः उपजीवकः भवति तदुपजीव्यस्य पूर्वपदार्थप्रधान इत्यादि उत्सर्गस्य तद् उपजीव्यस्य वन्दर्केल व्यपेक्षावादस्य युक्तिभाष्यविरुद्धत्वेन अयुक्तत्वे सति तदुपजीव्यस्य तदुपजीव्यः उपजीवकः इति वा उपजीव्यः तदुपजीव्यः इति अहम् एवं वदामि उपजीव्यः कः इत्युक्ते पूर्वपदार्थप्रधानः तत् अव्ययीभावः इति अयं वादः उपजीव्यः व्यपेक्षावादः तावत् மாற்றி சொல்கிறேன் நான் இல்லைடா व्यपेक्षावादः उपजीव्यः व्यपेक्षावादः இல்லைடா யார் வந்து व्यपेक्षावादः उपजीव्यः व्यपेक्षावादः उपजीवति इति उपजीवकः एवञ्च उपजीवनक्रियायां यः कर्ता विद्यते सः उपजीवकः इत्युक्ते कः तावत् अन्यं कञ्चन अन्यत् किञ्चन यः आश्रयति सः उपजीवकः
यः आश्रीयते सः उपजीव्यः। उपजीव्यते इति उपजीव्यः नाम मूलभूतस्य आश्रयभूतस्य किं नाम उपजीव्यः इति नाम। यः आश्रयार्थं गच्छति सः उपजीवकः। एवं च अत्र अस्माकं पक्षे किम् अपेक्षावादः विद्यते किल। अपेक्षावादः अत्र पङ्क्तिरीत्या यदि पश्यामः अपेक्षावादः कः इत्युक्ते उपजीवकः। पूर्वपदार्थप्रधानः इति तावत् उपजीव्यः इत्युक्ते अयम् अभिप्रायः। पूर्वम् इति एकं पदम् अस्ति, पूर्वपदस्य एकः अर्थः अस्ति, तस्य अर्थस्य प्राधान्यम् इति अङ्गीकारे कृते एव परस्परं तयोः व्यपेक्षा इति वादः भवति। நான் உனக்கு சொல்லும்போது நான் முதல்ல கொஞ்சம் முன்னாடி இந்த பூர்வம் மயா கथन वेलायां मया एवमेव उक्तं परस्परव्यपेक्षा अस्ति इत्युक्ते एव कस्य अर्थस्य प्राधान्यम् அங்கே என்னன்னா அது சின்ன விஷயம் என்னன்னா पूर्वपदार्थप्रधानः उत्तरपदार्थप्रधानः इति व्यवहारः विद्यते किल। तत्र पूर्वम् एकं पदं तस्य पदस्य एकः अर्थः इति न केवलम् एतावता परिसमाप्तिः अपितु तयोः प्राधान्यम् इत्यपि एकः अंशः। प्राधान्यम् इति अंशं त्यक्त्वा यदि पश्यामः तर्हि पूर्वम् इति एकं पदं पूर्वपदस्य अर्थः इति एकः विद्यते इति अङ्गीकारः। तथा अङ्गीकारे कृते एव किं भवति व्यपेक्षा भवति। पूर्वपदार्थप्रधानः इति वदामः किल, तत्र प्राधान्यम् अंशं त्यक्त्वा चिन्तयतु। पूर्वपदार्थः उत्तरपदार्थः उभयपदार्थः इति एवं व्यवहारः। तादृशव्यवहारम् आश्रित्य एव व्यपेक्षावादः। तत् सत्यमेव। प्राधान्यम् इति यदा वदामः तस्मिन् अंशे किं भवति, व्यपेक्षायां सत्यामेव तयोर्मध्ये कस्य अर्थस्य प्राधान्यम् इति भवति। पुरिञ्जिदा कोञ्चं व्यत्यासं நான் முதல்ல इतः पूर्वं प्रथमं पाठनवेलायां मया तत् विचिन्त्य तम् आशयं विचिन्त्य एव मया उक्तं। किमुक्तं, व्यपेक्षावादः तावत् व्यपेक्षावादः एव मूलभूतः तावत् उपजीव्यः। तदाश्रित्य एव अयं भवति। सत्यं। परन्तु अत्र पङ्क्तिः कथं विद्यते इत्युक्ते पूर्वपदार्थप्रधानः इत्यादि वादे प्रधान इत्यादि अंशं त्यजतु। पूर्वं पदं पूर्वः पदार्थः, उत्तरं पदम् उत्तरः पदार्थः इति व्यवहारः। तादृशव्यवहारे सत्येव परस्परं व्यपेक्षा भवति। व्यपेक्षावादस्य तर्हि अयं व्यपेक्षावादस्य युक्तिभाष्यविरुद्धत्वेन अयुक्तत्वे सति तदुपजीव्यस्य तस्य उपजीव्यः, तस्य इत्युक्ते व्यपेक्षावादस्य उपजीव्यः आश्रयः कः, पूर्वपदार्थप्रधानः। ஆனால் இந்த கிரமம் சரியா இல்லைல்ல? ஆமாம் அப்படின்றது சரியா இல்லை. ஏன்னா அபேட்சாவாதस्य யுக்திபாஷ்ய விருத்தத்வேன அயுக்தத்வே சதி ததுபஜீவியस्य இங்கே என்ன பண்ணார்னா தன் மூலகः, இது நல்லா இருக்குடா, தன் மூலகன்ற சப்தம் மூலத்தில் இருக்குடா. व्यपेक्षावादस्य युक्तिभाष्य विरुद्धत्वात् तन्मूलकः इत्युक्ते व्यपेक्षावादं मूलकः। व्यपेक्षावादं मूलत्वेन आश्रित्य यः अन्यः कश्चन विद्यते तर्हि व्यपेक्षावादः उपजीव्यः, अन्यः कश्चन उपजीव्यः. அதுவே நல்லா இருக்கு, அதுதான் சரியா இருக்கு. ஆனால் இங்கே என்ன தது உபஜீவியस्य இருக்கு பார். அப்போ ததுபஜீவியஸ்யன தஸ்ய உபஜீவியः, तस्य उपजीव्यःனா व्यपेक्षावादस्य उपजीव्यः. तर्हि व्यपेक्षावादः उपजीवकः स्यात्. तर्हि तथा यदि अङ्गीकुर्मः तर्हि இது ஒரு வியாக்கியானம் பண்ண வேண்டியதாக இருக்குடா. அதான் கொஞ்சம் நாம் சொல்லணும், மாற்றி வச்சிடணும். ததுபஜீவியஸ்யனா இங்கே பார், சஹ உபஜீவியः யஸ்ய சஹ ததுபஜீவியःனு வச்சிருக்கு. சஹ நாம व्यपेक्षावादः
उपजीव्यः मूलं यस्य पूर्वपदार्थप्रधानः इत्यादि व्यवहारस्य सः व्यवहारः तदुपजीव्यः அப்படி வச்சுக்கோ. அப்படின்னா தான் தன்மூலக்காக சரியாகும். ஆனால் ஜென்ரலாக வந்து सर्वत्र यदा कश्चन समासः प्रयुज्यते तदानीं झटिति तत्पुरुषसमासत्वेन आश्रित्य एव अस्माकं बुद्धिः प्रसरति. तदुपजीव्यः तेन उपजीव्यः तस्य उपजीव्यः அப்படி தான் வரும். இப்போ என்ன பண்ணுறது, சஹா உபஜீவ்யः यस्य सः அப்படி சொன்னால் தான் சரியாகும். சரியா? तदुपजीव्यस्य पूर्वपदार्थप्रधान इत्यादि उत्सर्गस्यापि अयुक्तत्वम् इति भावः. अयुक्तः अपि उत्सर्गः रेखागवयवत् परम्परया समासार्थबोधकः भवति इत्याह मया उक्तं. किन्तु रेखागवय इति यथा हि रेखागवयस्थितलाङ्गूलादिना चेतनपशुस्थितलाङ्गूलाद्यवयवानां बोधः तेन तादृश अवयववान् पशुः बुध्यते इति परम्परया वास्तवपशुं बोधयति. तद्वत् पूर्वपदार्थप्रधानः इत्यादि उत्सर्गेण समासादिवृत्तिनिष्ठशक्तेः बोधः तेन च समासादिवृत्त्यर्थः बुध्यते इति परम्परया उत्सर्गः विशिष्टार्थं बोधयति इति मन्यमानः समादधाति. परम्परया कथं बोधकः चेत् सः वदति. इदानीं रेखागवयः रेखया रेखाचित्रेण कञ्चन गवयं तावत् लिखति. अयं पश्यति. दर्शनवेलायां झटिति रेखागवयं महान्तं पशुं न स्वीकरोति. अयं तत्र विद्यमानं लाङ्गूलं पश्यति. एवञ्च लाङ्गूलं तावत् लाङ्गूलविषयकज्ञानं भवति. तदनन्तरम् एतद् लाङ्गूलं रेखागवये भवति इति न चिन्तयति. एतत् सदृशं लाङ्गूलम् अन्यत् किञ्चन रेखागवये भवेत् इति निश्चिनोति. तदनन्तरं रेखागवये अन्यम् अवयवं पश्यति, पादं पश्यति. एवञ्च पादविषयकज्ञानं भवति. एतत् पादसदृशमेव पादान्तरं वास्तविकरेखापशौ भवेत् इति निश्चिनोति. एवञ्च क्रमशः अवयवानां ज्ञानं भवति. तदनन्तरम् एतादृश सकल अवयवविशिष्टत्वेन एतादृश न एतत् सदृश तदेव एतादृश इत्यर्थः. एतादृशशब्दस्य एतत् सदृश इत्यर्थः. एतेषाम् अवयवानां एतैः अवयवैः सदृशाः ये अन्ये अवयवाः तादृश अवयवैः विशिष्टः कश्चन एव वास्तविकगवयः इति जानाति. एवञ्च रेखागवयवे विद्यमानाः अवयवाः क्रमशः यथा वा मया इदानीम् उक्तवत् वास्तविकगवयं बोधयन्ति तथा एव समुदायस्य शक्तिः अस्ति इति ज्ञानं कदा भवति इत्युक्ते अवयवानां ज्ञानम् अवयवार्थानां ज्ञानम् अवयवार्थानां मध्ये परस्परं विपेक्षावादः इति एतेषु जातेषु एव ज्ञातेषु एव तदनन्तरम् एकार्थीभावरूपसामर्थ्यज्ञानं भवति. अवगतं वा इति वदति. पश्यतु कथमस्ति. यथा हि रेखागवयस्थितलाङ्गूलादिना रेखागवये किम् अस्ति, लाङ्गूलमस्ति, पादः अस्ति, अन्यत् किमस्ति इति न जाने अहं. शृङ्गमस्ति वा न वा इति न जाने. ஆனால் எங்கள் வாத்தியார் எனக்குலாம் சொல்லும்போது ரேகாகவயம்னா ஒட்டகச்சிவிங்கின்னு சொல்லுவார்களா. சிலதெல்லாம் அவள் என்ன நினச்சின்னு சொன்னாலே புரியல எனக்கு. எங்கள் மீமாம்சா வாத்தியார் பாடம் நடத்தும்போது ரேகாகவயம் கவயா அப்படின்னா வந்து ஒட்டகச்சிவிங்களா அப்படின்னாரு. ஆனால் எனக்கு ஒட்டகச்சிவிங்கும் பசுவும் அதுக்கும் சம்மந்தமே இல்லைடா. எதை வச்சுன்னு சொன்னாலே அது இதாக இருக்கும். அப்புறம் இன்னொன்று வந்து நகலஞ்சம் பக்ஷேத்து களஞ்சம்னு சொல்லுவார் இல்லையா. களஞ்சம்னா சில பேர் விஷம்னு சொல்லுவாள். எனக்கெல்லாம் பாடம் சொல்லும்போது என்ன பண்ணால் வந்து பூண்டு இதுக்கெல்லாம் களஞ்சம் பேருன்னு சொல்லிட்டான். ஆனால் இப்போ சமீப கிரந்தங்களில் பார்த்தோம்னா விஷபான வித்த மிருகமாம்சம்ன்றா. விஷமான பானத்தினால ஒரு மிருகத்தை அடிச்சேன்னா அதனுடைய மாம்சத்துக்கு களஞ்சம்னு பேர். இப்போ நீங்களாம் பாடத்தில் என்ன கேட்டிருக்கீங்க? யார் சொல்லியிருக்கா? ஒன்று தான் சொல்கிறதா?
கவயம்னா அது என்ன உதாரணம்? நான் இப்படிதான் சொன்ன திருப்பி அதே கேட்குறேன். வேற அதுதான் வேற அதுதான் சொல்லிட்டு ஒரு பேர் அந்த காட்டு எருமைன்னு யாரோ ஒருத்தர் ஏதோ சொன்னான். என்ன ஒருத்தர் வந்து எனக்கு ஒரு தடவை எங்கள் மீமாசாவாத்தியார் தான் ஞாபகம். அவர் வந்து ஒட்டகச்சிவிங்கின்னு சொன்னாங்க. ஆனால் நான் ஒட்டகச்சிவிங்கி சம்மந்தமே இருக்காதேன்னு நினச்சேன். ஏதோ ஒன்று பார்க்கலாம். அது எனக்கு தெரியல, நீங்கள் பார்த்துக்கோங்க. என்ன சொல்ல யதாஹி ரேகா கவயஸ்தித லாங்கூலாதினா. இப்போ நான் முதல்ல பாடம் சொல்லும்போது ரேகா கவயத்தை அப்படியே மொத்த சமூகத்தை வாங்கிக்கிற மாதிரி தான் நான் சொன்னேன், நீயும் புரிஞ்சுன்ட்டேன். ஆனால் இவர் அப்படி சொல்லலை. அவயவஷா தான் அது வந்து அவயவ சாதிருஷ்யம் வாஸ்தவிக பசு அவயவேஷு வித்யதே இதி நிச்சித்ய ததனந்தரம் தாதிருஷ சாதிருஷ்ய விசிஷ்ட அவயவ சங்காத்தா ஏவ கவயா அப்படின்னு ரொம்ப லேட்டாக வரும். புரிஞ்சுதான்? அப்படி தான் வரும் நமக்கு கூட. ஃபுல்லாலாம் மனசு வாங்கிக்குமா? வாங்கிக்க எதையுமே வாங்கிக்க. உனக்கு பிடிச்சதை கூட விட்டு விட்டால் தான் வாங்குவோம். அது யதாஹி ரேகா கவயஸ்தித லாங்கூலாதினா சேத்தன பசுஸ்தித. சேத்தன பசுனா அங்கே இருக்கிறது. லாங்கூலாதி அவயவானாம் போதா. அப்போ இப்போ என்ன போதம் வந்தது? அவயவ போதம் தான் வந்தது. அவயவி போதம் இன்னும் வரல. தேனச்ச தாதிருஷ அவயவவான் பசு புத்தியதே இதி ஏவம் ரீத்யா பரம்பரையா வாஸ்தவக பசும் போதயதி சஹா ரேகாகவயः. ரேகாகவயः தாவது சாட்சாத் ந ஸ்வனிஷ்ட அவயவ சதிருஷ பசுனிஷ்ட அவயவ விசிஷ்டத்வேன பசும் போதயதி கவயः இது. तेन च तादृश इति बुध्यते बोधयति. तद्वत् पूर्वपदार्थप्रधानः इत्यादि उत्सर्गेण समासवृत्तिनिष्ठशक्तेः बोधः इति उत्सर्गेण समासवृत्तिनिष्ठशक्तेः समासवृत्तिः तत्र निष्ठशक्तिः तावत् अवयवशक्तिः. अप अवयवशक्तिबोधं एतादृश अवयवशक्तिविशिष्टः विशिष्टाशक्तिः यद् समुदायम् இங்கே வந்து விட்டு விட்டா வாங்கிட்டு இது ஒன்று பேசுவதையோ அதே மாதிரி அவயவார்த்தத்தை வாங்கிட்டு ஏதாதிஷ அவயவார்த்த விசிஷ்ட அவயவி யதாவா பசு அவயவ விசிஷ்ட பசு தத்வத் அவயவார்த்த விசிஷ்ட ஏகः एव अर्थः समुदायार्थः. तेन च समासादिवृत्त्यर्थः बुध्यते इति परम्परया उत्सर्गः परम्परया विशिष्टार्थं बोधयति या इति मन्यमानः. இந்த மன்யமான சப்தம் கூட ஞாபகம் வச்சுக்கோங்க. இன்றைக்கி நவீனால் நம்ம மன்யமான சப்தத்தை வந்து என்னடா உனக்கு அப்படி ஒரு நினப்பா, அதாவது எதாவது மித்யாஜானம் வித்தியதே மித்யாஜான விஷய ஏவ மன்யத்தே ஏவம் மன்யமானஹா அப்படின்றாங்க. நினைக்கிறான்னா சிந்தனம் இது அந்நியத்தை தப்பாக நினைக்கிறான் இத்தியர்த்தே ஏவ மன்யமானஹா இது. परन्तु प्राचीने प्रभायामपि इति मन्यमानः इति प्रयोगः अस्ति. इत्युक्ते इति चिन्तयन् इत्येव अर्थः. मन्यमानः समादधाति समासे खलु भिन्नैव बहूनां वृत्तिधर्माणाम् इति न्यूनतां परिहर्तुमाह समास इति எதுக்கு அது சொன்னார்? वृत्तिमात्रोपलक्षणम् कृदन्तादि वृत्तिरित्यर्थः. इदानीं मूले वस्तुतः समासे खलु भिन्ना इति उक्तं, परन्तु भिन्ना शक्तिः भिन्ना इत्युक्ते विशिष्टा एका शक्तिः. विशिष्टा इत्युक्ते कैः विशिष्टा इति संशये तत्र अवयवार्थविशिष्टा अवयवार्थविशिष्टा. अवयवार्थ इत्युक्ते सः पृच्छति, हे अवयवाः एव न सन्ति इति वदसि, यदि अवयवाः यदि न सन्ति तर्हि अवयवार्थाः न भवेयुः, यदि अवयवार्थाः न भवेयुः तर्हि अवयवार्थविशिष्टः कश्चन कथं वा सिद्ध्यति? पुरुञ्जिदा इदानीं किं वक्तव्यं ननु विशिष्टार्थः कश्चन अङ्गीक्रियते, अनेकार्थविशिष्टत्वेन अन्यः कश्चन अङ्गीक्रियते, परन्तु राज इति एतद् अवयवार्थत्वेन न,
यदा एकार्थीभावरूपसामर्थ्यम् अङ्गीकुर्मः तदानीं किं भवति राजपुरुषः इति उक्ते कीदृशविशिष्टार्थः विशिष्टार्थस्वरूपं कथं भवति इति पृष्टे राजसम्बन्ध्यभिन्नः पुरुषः राजसम्बन्ध्यभिन्नः पुरुषः इत्युक्ते अयं विशिष्टार्थः कैः विशिष्टः अयम् अर्थः इत्युक्ते राज इति अनेन अर्थेन विशिष्टः सम्बन्धपदार्थेन विशिष्टः सम्बन्धिपदार्थविशिष्टः एवं किल वक्तव्यं तर्हि एते सर्वेपि राजपुरुष इति अवयवादेव प्राप्ताः इति सः पृच्छेत् ननु राजपुरुषः इत्यत्र राज इति अंशादेव राज इति अर्थप्राप्तिः इति तथा न समुदायात् एतेषां सर्वेषामपि अर्थानां प्राप्तिः एतेषां सर्वेषामपि अर्थानां पृथक् प्राप्तिः न एतैः सर्वैः अर्थैः विशिष्टत्वेन अन्यस्य कश्चित् अवगपुरिदा एवञ्च एतेषां विशेषणार्थानाम् एकैकस्मात् भागात् न प्राप्तिः समुदायादेव प्राप्तिः அப்படி சொல்லணும் அவயவன் சொல்லும்போது அந்தந்த நீ திருப்பி கேள்வி கேட்பா அந்த சமாசத்தில் இருக்கக்கூடிய அவயவமே இல்லைன்னு சொல்லிட்டு திருப்பி எங்கடா வந்தேன்னு கேட்பா புரிஞ்சா கேள்வி முடிச்சுட்டா இது अन्यः विषयः समासे खलु भिन्ना शक्तिः समासे भिन्ना शक्तिः इति अङ्गीकृतं परन्तु कृदन्तविषये तथा नास्ति वा तद्धिते भिन्ना शक्तिः न सर्वत्र एवं यत्र यत्र तावत् अनेकेषां पदानां सङ्घातः यत्र अङ्गीक्रियते तत्र सर्वत्र भिन्ना शक्तिः अङ्गीकार्या परन्तु त्वया अस्मिन् श्लोके अस्यां कारिकायां समासे इति केवलं समासे एव भिन्ना शक्तिः अङ्गीक्रियते इतिवत् त्वया उच्यते किं तथा अस्ति वा इत्युक्ते सः वदति ननु तत्र तस्मिन् श्लोके तस्यां कारिकायां तावत् स्थानं नास्ति इति कृत्वा मया समासे इति प्रयुक्तम् एवञ्च इदं समासे इति पदं सर्वासामपि वृत्तीनाम् उपलक्षणम् एवञ समासे इत्युक्ते कृत् तद्धित समास एकशेष सनाद्यन्तधात्वाख्य पंचवृत्तिषु इति स्वीकरणीयम् वृत्तिमात्र उपलक्षणं मात्रशब्दस्य वृत्तिसामान्य इत्यर्थः वृत्तिसामान्यम् इत्युक्ते यत्र यत्र यद्यत् वृत्तित्वावच्छिन्नं विद्यते तस्य सर्वस्यापि ग्रहणम् इत्यर्थः समासोऽपि वृत्तित्वावच्छिन्नः कृदन्तोऽपि वृत्तित्वावच्छिन्नः वृत्तिमात्र उपलक्षणं वृत्तिमात्रस्य इत्युक्ते सर्वासामपि वृत्तीनाम् उपलक्षणं किं पदम् उपलक्षणं समासे इति पदम् कृदन्तादिवृत्तिरित्यर्थः मात्रशब्दः कृत्स्नार्थकः इति भावः सम्पूर्ण वृत्तिमात्र इत्युक्ते सकलवृत्ति इति मया उक्तम् अमरकोशः कथं विद्यते मात्रशब्दस्य कृत्स्नार्थे इति किमपि विद्यते किल भवतु एकोपस्थितिजनकसमुदायशक्तिरूपवृत्त्याश्रयत्वात् कृदन्तादीनां वृत्तिरिति व्यवहारः இதெல்லாம் உங்களுக்கு அதில் இருக்காது இல்லையா இதில் இருக்கும் ஏகோபஸ்திதிஜனக சமுதாய சக்தி ரூப விருத்தியாஸ்ரயத்வாத் என்ன புரிஞ்சதில்ல புரியலையா சரி भवतु इदानीं कश्चन शब्दः विद्यते शास्त्रदृष्ट्या व्याकरणशास्त्रदृष्ट्या यदि पश्यामः तस्मिन् शब्दे अनेके अवयवाः सन्ति अनेकेषु अवान्तर अवयवेषु सत्सु अपि सः शब्दः सम्पूर्णः सन् एकया एव वृत्त्या एकाम् एव वृत्तिम् आश्रित्य यथा वा यागः स्वर्गजनकः इत्युक्ते अवान्तर अदृष्टानि बहूनि स्वीक्रियन्ते तथापि महापूर्वम् इति एकम् अङ्गीक्रियते एवञ्च
स्वर्गजनकं किम् इत्युक्ते महापूर्वद्वारा एव स्वर्गः भवति। अवान्तर अदृष्टानां तावत् तत्र न गणनं। तद्वत् अवान्तरशब्देषु सत्सु अपि यः कश्चन समुदायः स्वनिष्ठया एकया एव वृत्त्या उपस्थितिं जनयति, तादृशवृत्तेः किं तादृशवृत्तित्वं यत्र यत्र विद्यते तत्सर्वं वृत्तिः इति व्यवह्रियते। एकोपस्थितिजनक, एका उपस्थितिः नाम ज्ञानम्, एका एव उपस्थितिः। राजपुरुषः इत्यस्मादेव एका एव उपस्थितिः। का उपस्थितिः? राजसम्बन्धी भिन्नः पुरुषः। दाशरथिः, दशरथ अपत्यं पुमान्, एका एव वृत्तिः। दशरथ इत्युक्ते दशरथ इति अस्मात् भागात् दशरथ इत्यर्थस्य प्रतीतिः। दा इति आकार इकारयोः सम्मेलनेन किम् अपत्यरूपस्य तथा नास्ति। एवञ्च मिलित्वा यत् पाचकः, पाककर्ता, सम्पूर्णभागादेव। कृत् तद्धितसमासः, एकशेषः। रामौ इत्यस्मात् द्वयोः रामयोः प्रतीतिः। तत्र राम इत्यस्मात् एकस्य रामस्य, औ इत्यस्मात् द्वितीयस्य रामस्य इति तथा न। सनाद्यन्तधातवः। चिकीर्षति इत्यत्र चिकीर्ष, चिकीर् इत्यत्र कर्तुम् इत्यर्थः, स इत्यस्य इच्छा इत्यर्थः, तथा न। एवञ्च एकोपस्थितिजनक समुदायशक्तिरूपवृत्तित्वम्, एकोपस्थितिजनकसमुदायशक्तित्वं वृत्तित्वम्, एकोपस्थितिजनकसमुदायशक्तित्वं वृत्तित्वं। तादृशवृत्तित्वस्य आश्रयः यः विद्यते सः सर्वोऽपि वृत्तिः। वृत्त्याश्रयत्वात् कृदन्तादीनां वृत्तिरिति व्यवहारः। पदविधिरिति, पदविधिः அப்படின்னு இந்த விதி சப்தம் இருக்கு பார், அது வேற ஒரு இது. சமர்த்த பதவிதிஹி. நாம் என்ன பண்ணுவோம், விதி சப்தஸ்ய விதானம் விதிஹின்னு ஒரு இடத்துல விதீயதே இதி விதிஹின்னு, விதீயதே அனேன இதி விதிஹி. विधानं विधिः इत्यत्र विधानं व्यापारः, विधानक्रिया। विधीयते इति विधिः इत्युक्ते विधानक्रियायां कर्मीभूतः यः विधीयते सः। विधत्ते इति विधिः इत्यत्र विधानक्रियायां कर्ता यः सः। एवं तत्र तत्र अङ्गे इदानीं समर्थपदविधिः इत्यत्र कथं? विधीयते इति विधिः कर्मणि कि प्रत्ययः, कर्मणि कि प्रत्ययः कुत्र कः? वि इति उपसर्गपूर्वकात् धान्य धातोः कि प्रत्यये ककारलोपे इत्यत्र किं धकारोत्र आकारस्य च लोपे वि ध कि इत्यत्र इकारसंयोगे विधिः, विधि इति शब्दः निष्पद्यते। सूत्रं किम्? घोः किः सूत्रं पश्यतु। कुघोः वा किं सूत्रमस्ति? उपसर्गे घोः किः, तदेव उपसर्गे घोः किः। उपसर्गे वि इति उपसर्गः अस्ति, घोः घु, घु इति दाधाघु अदा, घु गुसंज्ञकः धान्यधातुः विद्यते। उपसर्गे घोः किः इत्यनेन कि प्रत्ययः। कर्मणि कार्यम् इत्यर्थः। यच्च विधिशब्दस्य विधानक्रियायां कर्मीभूतम् इत्युक्ते कार्यं। विधानक्रियायां कर्मीभूतः किं रूपः? कार्यम् इति उच्यते। कार्यं पदानां विधिः शेषलक्षणषष्ठ्यन्तेन समासः पदसम्बन्धी इत्यर्थः। इदानीम् एवञ्च समर्थः विधिः,
विधिः इति पुल्लिङ्गशब्दः विधिशब्दस्य अर्थः तावत् कार्यम् इति अङ्गीकर्तव्यम् एवञ्च विधिः कथं स्यात् समर्थः स्यात् कार्यं कथं स्यात् समर्थं स्यात् कार्यम् इत्युक्ते किं सम्बद्धं कार्यम् इत्युक्ते पदसम्बद्धं कार्यम् इत्युक्ते पदानि आश्रित्य यत्किञ्चित् कार्यं केनचित् विधिना विधीयते पदानि आश्रित्य पदानि उद्दिश्य यत्किञ्चित् कार्यं यत्किमपि कार्यं भवतु यः कोऽपि विधिः भवतु सः किमित्युच्यते पदविधिः पदकार्यं सर्वं किं कथं स्यात् समर्थं स्यात् समर्थं नाम समर्थाश्रितं स्यात् समर्थम् एवञ्च पदयोः मध्ये यदि सामर्थ्यं स्यात् तदानीमेव सामर्थ्यविशिष्टपदानि उद्दिश्य एव कार्यं सदा कर्तव्यं पदमस्ति इति कृत्वा कार्यं न कर्तव्यं तानि पदानि समर्थानि भवेयुः व्याकरणशास्त्रे पदानि उद्दिश्य पाणिनिः यदि किञ्चित् कार्यं विधत्ते तर्हि पदं पर्याप्तमिति न चिन्तनीयं तदपि पदं कथं स्यात् समर्थं स्यात् सामर्थ्ययुक्तं स्यात् पदसम्बन्धी इत्यर्थः तथा च पदानां यत्कार्यं विधीयते पदानां कार्यम् इत्युक्ते तत्र शेषलक्षणषष्ठी पदங்களுடைய कार्यம்னா पदसम्बन्धப்பட்ட कार्यम् अर्थम् शेषषष्ठी शेषलक्षणषष्ठी इत्युक्ते शेषरूप अर्थम् आश्रित्य या षष्ठी सा शेषलक्षणषष्ठी लक्षणं न निमित्तं शेषरूपम् अर्थं निमित्तत्वेन आश्रित्य या षष्ठी सा शेषषष्ठी शेषलक्षणषष्ठी समर्थपदं व्याचष्टे विग्रहवाक्य उपरि समास इति वृत्तिमात्रोपलक्षणं समर्थः पदविधिः इत्यत्र पदम् उद्दिश्य यः विधीयते पश्यतु तत्र तावत् पदानाम् इति तावत् किं षष्ठी विद्यते सा षष्ठी का षष्ठी कर्मणि षष्ठी इति न उक्तम् अपि तु शेषलक्षणा शेषषष्ठी इति उक्तं यद्यपि षष्ट्याः अर्थः शेषः इति अङ्गीक्रियते परन्तु अस्माकं पदानाम् इत्यत्र पदानां तावत् किम् अङ्गीक्रियते पदानां कर्मत्वमेव एवञ्च पदानि उद्दिश्य किम् उद्दिश्य तर्हि पदानि इत्यत्र पदानि इति किं तत् कर्मपदं पदानि कर्मत्वेन उद्दिश्य वस्तुतः तत् कर्म एव परन्तु पदानां विधिः इत्यत्र षष्ठी का षष्ठी कर्मणि षष्ठी न अपि तु कर्मणि षष्ठी इति अङ्गीक्रियते तर्हि समासः न भवति कर्मणि च सूत्रेण निषेधात् अन्यः कश्चन सूत्रं किञ्चित् सूत्रं विद्यते अत एव शेषलक्षणषष्ठी இங்கே சொல்டா விட்றா இந்த இடத்துல விட்றா அங்கே சரி பண்ணிடலான்டான்றவர் இங்கே கர்மணி ஷஷ்டி நம்ம கர்மரூபமான அர்த்தம் தான் நமக்கு தேவை ஆமாம் பதங்களை வந்து கர்மத்வேன உத்தேசித்து எந்த காரியம் விதிக்கப்படுறதோ அதனால் கொஞ்சம் पदानां विधिः इति शेषलक्षणषष्ठ्यन्तेन पदसम्बन्धी इत्यर्थः तथा च पदानां सतां यत्कार्यं विधीयते इत्यर्थः समर्थपदं व्याचष्टे विग्रहवाक्यं भवतु वा श्रीगुरुभ्यो नमः।